ॐ श्रीगणेशाय नमः। अथ श्रीकनकधारास्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः। प्रेमत्रपाप्रणिहितानि गतागतानि मालाद्रसोर्मधुकरीव महोत्पलेया। सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्तृतकनीकपक्ष्मनेत्रम्। भूते भवेन्मम भुजङ्गशयाङ्गनायाः। वावन्तरे मधुजिताश्रितकौस्तुभेया। हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला। कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे। धाराधरे स्फुरति यात्तडिदङ्गनेवा। मातुः समस्तजगतां महनीयमूर्त। भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमता किल यत् प्रभावान्। माङ्गल्यभारि मधुमाथिनि मन्मथेना। मय्या पतेत् देहमन्थरमीक्षणार्धम्। मन्दालसञ्चमकरालयकन्यकायाः। दद्यादयानुपवनो द्रविणाम्बुधाराम्। अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरम्। नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्र। दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां। पुष्टिं प्रशिष्ट मम पुष्करविष्टिरायाः। गिर्देवतेति गरुडध्वजसुन्दरीति। शाकम्भरीति शशिशेखरवल्लभेति। षष्ठीस्थितिप्रलयकेलिसुसंस्थितायै। तस्यै नमस्ते भुवनैकगुरोः तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै। रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै। नमोऽस्तु दुग्धोदधिजन्मभूत्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रिय नन्दनानि। साम्राज्यदानि विभवानि सरोरुहाक्षि। तद्वन्दनानि दुरिताहरणोद्यतानि। मामेव मातरन् संकलयन्तु मान्ये। यत्कटाक्षसम्पासना विधि सेवकस्य सकलार्थसम्पदः। स
संतनोति वचनांग मानसैस्त्वां मुरारिहृदयेश्वरीं भजे। सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्य शोभे। भगवति हरिवल्लभे मनुगे त्रिभुवन भूतकर प्रसीद मह्यम्। दिग्गस्तिभि कनककुम्भ मुखावशिष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं। प्रातर्नमामि जगतां जननीं शेष लोकादिनाथ गृहिणीं मृताद्यपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गे तैरपाङ्गै। अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया। स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणादिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि। मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्यसीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीकपक्ष्मनेत्रम्। भूते भवेन्मम भुजङ्गशयाङ्गनाया वावन्तरे मधुजिताश्रितकौस्तुभेया। हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला। कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरेश्वरतियात्तडिदङ्गनेवा। मातुः समस्तजगतां महनीयमूर्त भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभारि मधुमाथिनि मन्मथेना। मय्या पतितदेहमन्थरमीक्षणार्धम् मण्डालसञ्चमकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टिराया। गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति। षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्ते भुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै। रत्यै नमोऽस्तु रमणीयगुणार्णवायै।
शक्तै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रिये नन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरन् संकलयन्तु मान्ये यत्कटाक्षसम्पासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुके त्रिभुवनभूतिकर प्रसीद मह्यं दिग्गस्तवे कनककुम्भमुखावशिष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीं मृताद्यपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गे तैरपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रिपाप्रणिहितानि गतागतानि मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्तृक्तकनीकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाया वावन्तरे मधुजिता श्रुतिकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारे धाराधरेश्वरति यात्तडिदङ्गनेवा मातुः समस्तजगतां महनीयमूर्त भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेना मय्या पतितदेहमन्थरमीक्षणार्धम् मण्डालसञ्चमकरालयकन्यकाया दद्यातया नुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टा
विशिष्टमतयोऽपि यया दया रुद्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टिराया गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्ते भुवनैकगुरोः तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रिये ये नन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षी तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरन् संकलयन्तु मान्ये यत्कटाक्षसम्पासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुके त्रिभुवनभूतिकर प्रसीद मह्यं दिग्गस्तिभि कनककुम्भमुखावशिष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीं मृताद्यपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गे तैरपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः अङ्गं हरेः पुलकभूषणमाश्रयन्ति भ्राङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रिपाप्रणिहितानि गतागतानि मालाद्रसोर्मधुकरीव महोत्पलेया सा मे श्रियन्ते सतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्यसीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाया वावन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति यात्तडिदङ्गनेवा
मातु समस्त जगता महनीय मूर्त भद्राणि मे दशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभारि मधुमाथिनि मन्मथेना मय्या पतितः मन्थरमीक्षणार्धं मण्डालसञ्चमकरालयकन्यकाया दद्यातया नुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टिराया गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति षष्ठीस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्ते भुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रिये नन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरन् संकलयन्तु मान्ये यत्कटाक्षसम्पासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसजिनले सरोजहस्ते धवतलराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनुके त्रिभुवनभूतिकर प्रसीद मह्यं दिग्गस्तिभि कनककुम्भमुखावशिष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीं शेष लोकादिनाथगृहिणीं मृताद्यपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गे तैरपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ते स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशया